विश्वाजीत विश्वजित कर्ता विश्वात्मा विश्वतो मुखा विश्वेश्वरो विश्वयोनिः नित्यात्मा जितेन्द्रियाः कला हृस्या कलाकर्ता कलाः कलनाशना महायोगी महाबुद्धि महात्मा सुमहाबलाः प्रभुर्विभूभूतनादो भूतात्मा भुवनेश्वराः भूता भव्यो भवित्तात्मा भूतानादः कर्णः शिवा शरण्या कमलानादो ननदानो नन्दवर्धना वरिण्यो वरदो योगिसु संयुक्त प्रकशाशका वाक्प्रणा परमा प्राणा प्रीतात्मा प्रियतः प्रिया नया सहस्रपत् सदुर्दिव्या कुंडलो मंडिताः अयंगाधरि धीरात्मा प्रचेता वायुवाहनः समहिता मतिदीर्धता विधता कृतमंगलाः कपर्दी कपलाकृतरुद्रा सुमना धर्मवत्सलाः समयुक्तो विमुक्तात्मा कृतात्मा कृतनंवराः अविचिन्त्य वपुश्रेष्ठो मत्ययोगी महेश्वरः कंठाकमधिरधित्यो नित्यात्मा निरकुला कामकारुणिककर्तार्थ कमलाकार बोधनः सप्तासप्तिरच्युतात्याम् महाकारुणिक उत्तम संजीवनो जीवनादो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागी बृहस्त्वजः वृक्षापिः कलपकर्ता कल्पान्तकारुणो रविः एकाकर तथा मौनी सुरतो रतिनां वरः सक्रदो धनुरस्ममिली तेजो रस्विरिभावसु दिव्याकृद्दीनकृद्देवो देवादेवो दिव्यस्पतिः दीननाथो हरो होता दिव्यबाहुरदिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेतः परवनः परापरज्ञानस्तरनिरजुमली मनोहरः प्रज्ञानः प्रज्ञपतिः सूर्य सविता विष्णुरमन् सदा गतिरगन्धवहो विहितो विदिरासुगः पटिङ्गा पटङ्गास्तु वन्निरगङ्गो विहङ्गो वरः हर्व्यासवो हरिस्तास्वका हरिदासवो जगत्प्रियः त्रयम्बकः सर्वदा मनो भावितात्माभिसवरगः आलोक्रीलोकनाथो लोकालोकनन्तमस्कृतः कालः कल्पान्तका वहिंस्पतः
संप्रातापनः विरोचनो विरूपाक्ष सहस्राक्षा पुरंदरः सहस्ररमिरो मिहिरो विविदांबरभूषणः कगः पटर्दनो धन्यो अयगो वागदीश्वरः श्रीमानसिशिरो वाग्मी श्रीपति श्रीनिकेतनः श्रीकंठ श्रीधर श्रीमन् श्रीनिवासो वासुप्रदः कामाकारी महामायो महोग्रो विदितामयः तीर्थाक्रियावंसुनयो विभक्तो भक्तवत्सलः कृतिः कृतिकारो नित्य कुंडली कवचत्रतिः हिरण्यरेतः सप्तास्व प्रयातात्मा प्रणातपः बुद्धिमानामरश्रेष्ठो रोचिस्नुः पकसाननः समुद्रोदनदो दाता मन्दाता कस्मलापः तमोघ्नो द्वान्तता महिरिहोतो नत्करो न गुह पशुमान् प्रयतानन्दो भूतेश श्रीमतं वरः नित्योदितो नित्यरतः सुरेश सुरपूजितः अजितो विजितो जेता जंगमस्थवक्रमकः जीवानन्दो नित्यगामी विजेता विजयप्रदः जीवनादो नित्यगामी विजेता विजयप्रदः परज्ञानोऽग्निस्थितः स्थेयस्थविरोधनिरञ्जनः प्रद्योतनोरतारूढः सर्वलोकप्रकाशकः ध्रुवो मेसि महावीर्यो हंस संसारतारकः सृष्टिकर्ता क्रिया हेतुमारितांडो मारुतांपतिः मरुत्वान्तः सत्त्वस्ता भागो भर्गोर्यमा कपिः वरुणेशो जगन्नाटः कृत्कृत्यो सुलोचनः विवस्वान् भानुमान् कार्य कारणस्तेजसं निधिः असङ्गगामि तिग्मां सुर्गाहर्मां सूरदीप्तादितिः सहस्रदिधित्रिबृन्द सहस्रां सुर्वदीवाकरः गबाहिस्त्मान् दिदिस्त्मान् सर्गी मणिकुलयदयुतिः भास्करसूर्यकार्यज्ञा सर्वयज्ञास्तिस्नादितिः सूरज्येष्ठः सुरपतिर्भुज्नो वचसंपतिः तेजो निधिर्भ्रतेज बृहत्कीर्तिर्बृहस्पतिः अहिं मनुजोरितो दीमानामुक्ता कीर्तिवरदनः महावैद्यो गणापतिधरणेशो गणनायकः तीव्रप्रातापनस्तापि तापनो विश्वतापनः कार्तास्वरो हृषीकेश पद्मानन्दोतिनादितः पद्मनाभो मृहतारः
स्थितिमान् केतुमानाभः अनाद्यन्तोच्युतो विश्वो विश्वमित्रो गृहन्निर्वरात् आमुक्ता कावचो वग्नी कंकुनी विश्वभावनः अनिमित्ता गतिः श्रेष्ठा शरण्य सर्वतो मुखः विगाही वेणुसारः समायुक्त समाकृतः धर्मकेतुर्धर्ममरतिः संहर्ता संयनो यमः प्रणतार्तिहारो वायुः सिद्धकार्यो जनेश्वरः नभो विज्ञानहस्तयः सवितात्मा मनोहरः हरिहरिर्हरो वयुरुत्थो कालानलाद्युतिः सुखसेव्यो महातेजः जगतात्मेककारणम् महेन्द्रो विष्णुतु स्तोत्रं स्तुतिः प्रभाकरः सहस्रकार आयुष्मान् अरोष सुखदा सुखी व्याधिः सुखदा सुखं कल्याणः कलताम्बरः आरोग्यकारणं सिद्धिर्दिव्यदीर्भहस्पतिः हिरण्येरेत आरोग्यं विद्वान् भृन्दो बुद्धमहान् प्राण्वान् धृतमान् घर्मो घर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसनः सर्वशत्रुविनाशनः प्रांसुर्विद्युतो ननो द्योतो सहस्रकिरणः कृति केयूरीभुःसन्धोप्सि भषितो भजनो नलः शरण्यातीतारोहोत खद्योतः खगनास्थनः सर्वद्योतो भवद्योत सर्वद्युत्कारो मतः कल्याणः कल्याणकारः कल्यः कल्याकरः कविः कल्याणकृत् कैवल्यपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रसमं प्रियः उदारकर्मा सुनयः सुवर्चावकश्चो जीवः वर्चस्वी वर्चसा मिस्त्रा लोकेशो वसानुगः तेजस्वी सुयसा वस्ममी वर्णध्यक्षो बलिप्रियः यशस्वी तेजनो निलयस्तेजस्वी प्रकृतिस्थाः कस्कः शीघ्रागतिर्सगुगतिमान् कागः गोपतिर्घ्राह देवेशो गोमान्केह प्रभाजनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानुसुरान्तकः रक्षोज्ञो विष्णसामनः प्रीतिसुमनः प्रियः मरीचिमालिसुमातिः कृताभिज्ञा विशेषकः शिष्टाचरः सुभाकारः स्वचाराचारतत्परः मन्दारो मातरो वेणुः शुद्धापक्षमपत्तिरुगुहुरुः
सुविष्टो विशिष्टात्मा विद्ययो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञानः संसागो मोक्षदायकः सर्ववेद प्रगीतात्मा सर्ववेदालयो महान् वेदमूर्ति चतुर्वेदो वेदभृद्वेदपाकरः क्रियावानि सातो जिष्णुवर्यं सर्वं प्रदः व्रतचारी व्रताधारो लोकबन्धुरुलाकृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदितासयः आकारो भूषणो भूष्यो भूषणुर्भुवनपूजितः चक्रपाणी ध्वजधरः सुरेशो लोकवत्सलः वाग्मीं पतिर्महाभूः प्रकृतिविकृतगुणः अन्धकारापः श्रेष्ठो युगावर्तो युगादिकृतः अप्रमेया सदा योगी निराहंकारतस्वरः शुभप्रदः शुभासाष्टा शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैरनकारो वृद्धिदो नलः बालभृद्बालदो बन्धुमर्तिमान् बलिनाम्बरः अनङ्गो नागरजेन्द्रः पद्मयो निर्गडेश्वरः संवत्सररतिं नेता कलाचक्रप्रवत्ता कः पद्मेक्षणः पद्मयोनिः प्रभावानामरः प्रभुः सुमूर्ति सुमति सोमो गोविन्दो जगदादिजः पीतवासाकृनावास दिग्वासाद्विदिव्रतीः अतीन्द्रियो नेकरूपः स्कन्दः परपुरञ्जयः शक्तिमाञ्जलदुग्भ्रवं मोक्षस्य हेतुरन्यो निजः सर्वदर्शी जितादर्शो दुःस्वप्रणसुभन्धसः माङ्गल्यकर्ता तरन्निर्वेगं क्षमालापः सप्तक्सारो महामन्त्रो विशाखो यज्ञप्रियः विश्वकर्मा महाशक्ति द्युतिरीशो विहङ्गमः विकक्षणो दक्ष इन्द्र प्रत्युष प्रियदर्शनः अखिन्नो वेदनिलयो वेदा विद्येतसायः प्रभाकरो जितारूपिः सुजनोरुणशारदिः कुनासी सुरता स्कन्दो महितो भीमतो गुरुः ग्रहराजो ग्रहपतिर्ग्रहन्नस्क सत्रमण्डलः भास्करः सतानन्दो नन्दनो नरवाहनः मङ्गलोता मङ्गलवान् मङ्गल्यो मङ्गलावः मङ्गल्यचारुचारितः सीनः सर्वव्रताव्रतिः चतुर्मुखा पद्ममाली पुतात्मा प्रणतार्तिताः अकिन्कन्हा सतावीसो निर्गुणो
गुणवाचुचीः सम्पूर्णः पुण्डरीकाक्षो विद्ययो योगतात्परः सहस्रं सुकृतं मातिः सर्वज्ञः सुमती सुवाक् सुवाहनो मालदामा कृतारो हरिप्रियः ब्रह्मा प्रचेता प्रतिथा प्रयातत्मा स्थिरामकः सतविन्दुः सतामुखो गर्वियन्दालप्रभः धीरो महत्तरो विप्रा पुराणा पुरुषोत्तमः विद्याराजिदारराजो हि विद्यावान् भूतिदः स्थितः हनिरेद्यस्यावपुः श्रीमान् विपापमा बहुमङ्गलः स्वस्थिता सुरता स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः सर्गः सर्वगः सम्प्रकाशकः दयादुः सूक्ष्ममदिः सन्ति क्षेष्मक्षेपमतिप्रियः बुधारो भूपति वक्ता पवित्रात्मा त्रिलोचनः महावराह प्रिया कृताता भुक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोता महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः विचित्रार्था एकाकी सप्तसप्ति परात्परः सर्वोदति स्थितिकरः स्थितिस्तेयः स्थितिप्रियः निष्कलः पुष्कलो विभुवर्सुमान् वास्वाप्रियः पशुमान् वासवस्वामी वशुद्धामा वासुप्रदः बलावान् ज्ञानवांस्थविमोनिकरस्थिरु संस्थितः शङ्कलप्पयो निधाक्र भगवान् कारणः पः नीलकण्ठो धनाध्यक्षो सकातुर्वेदप्रियम्बदः वसत्कारोद्धगाता होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणो मुग्ध सन्देनाशनो वायुर्ध्वनि शुरनामस्कृतः विग्रही विमुलो विन्दुविस्को विमलाद्युतिद्युतिमान् द्योतनो विद्युविद्यवान् विदितो बलिः घर्मदोहिमदोहासः कृष्णावर्त्मा सुजीतः सावित्री भावितो राजा विश्वामित्रो घृणी विराट् सप्तार्ची सप्ततरुङ्गः सप्तलोक नमस्कृतः सम्पूर्णोता जगन्नाद सुमना शोभनप्रियः सर्वात्मा सर्वकृत्स्थितिः सप्तिमान् सप्तमी प्रियः सुमेधा मेदिको मेद्यो मेधावी मधुसूदनः अनिगीरः पटिकालाज्ञो धूमकाकेतु सुकेतनः सुखी सुखप्रदा सौख्यं कामी कृन्ति प्रियो मुनिः
उमापतिः सहस्रं सुप्रियकारी प्रियंकरः आनन्दिरूपो दिजितो रत्नकान्ति प्रभामयः जगत्प्रदीपो विस्त्रिणो महाविस्त्री नमः दलः एकाकृतातनानः स्वर्णरातन सर्वसारिदक्रीनीरालम्बो गगनांगो धर्मकर्म प्रभुवक्रित धर्मात्मा कर्मानं साक्षी प्रयत्याक्ष परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षोकारो महान् आधारभूतो रमित्मां स्थाच दन्दान्याकृतिः पापासंता पराहृता चामनोवान चित्तायकः रोगाहर्ता राज्यदायि रमणीया गुणो निः कालत्रयान्तरूपो मुनिवृन्दा नमस्कृतः संध्यारागायकः सिद्धः संध्यावन्दवनदितः साम्राज्यदाननिरतः समाराधाननोतस्वान् ॐ विश्वाजित् विश्वजित् कर्ता विश्वात्मा विश्वतो मुखा विश्वेश्वरो विश्वयोनिः नित्यात्मा जितेन्द्रियाः कलाहृस्या कलाकर्ता कलाः कलनाशना महायोगी महाबुद्धि महात्मा सुमहाबलाः प्रभुर्विभूभूतनादो भूतात्मा भुवनेश्वराः भूता भव्यो भवित्तात्मा भूतानादः कर्णः शिवा शरण्या कमलानादो ननदानो नन्दवर्धनाः वरिण्यो वरदो योगिसु संयुक्त प्रकशाशका वाक्प्रणा परमा प्राणा प्रीतात्मा प्रियतः प्रिया नया सहस्रपत्सदुर्दिव्या कुंडलो मंडिताः अयंगाधरि धीरात्मा प्रचेता वायुवाहनः समहिता मतिदीर्धता विधता कृतमंगलाः कपर्दी कपलाकृत रुद्रा सुमना धर्मवत्सलाः समयुक्तो विमुक्तात्मा कृतात्मा कृतनंवराः अविचिन्त्य वपुः श्रेष्ठो मत्ययोगी महेश्वरः कंठाकमधिरधित्यो नित्यात्मा निरकुला कामकारुणिककर्तार्थ कमलाकार बोधनः सप्ता सप्तिरचितत्याम्
महाकारुणिक उत्तम संजीवनो जीवनादो जयो जीवो जगत्पति अयुक्तो विश्वनिलयः संविभागी बृहस्त्वजः वृक्षापिः कल्पकर्ता कल्पांतकारुणो रविः एकाकरतता मौनी सुरतो रतिनां वरः सक्रदो धनुरस्ममिली तेजोरस्विरिभावसु दिव्याकृद्दीनकृद्देवो देवादेवो दिव्यस्पतिः दीननाथो हरो होता दिव्यबाहुरदिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेता परवनः परापरज्ञानस्तरनिरजुमली मनोहरः प्रज्ञानः प्रज्ञपतिः सूर्य सविता विष्णुरमन् सदा गतिरगन्धवहो विहितो विधिरासुगः पटिङ्गा पटङ्गास्तु वन्निरगङ्गो विहङ्गो वरः हर्व्यासवो हरिस्तास्वका हरिदासवो जगत्प्रियः त्रयम्बकः सर्वदा मनो भावितात्माभिसवरगः आलोक्रीलोकनाथो लोकालोकनन्तमस्कृतः कालः कल्पान्तकाह्वहिंस्पतः सम्प्रातापनः विरोचनो विरूपाक्ष सहस्राक्ष पुरन्दरः सहस्ररमिरो मिहिरो विविदाम्बरभूषणः कगः पटर्दनो धन्यो अयगो वागदीश्वरः श्रीमानसिशिरो वाग्मी श्रीपति श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमन् श्रीनिवासो वासुप्रदः कामाकारी महामायो महोग्रो विदितामयः तीर्थाक्रियावंसुनयो विभक्तो भक्तवत्सलः कृतिः कृतिकारो नित्य कुण्डली कवचप्रतिः हिरण्यरेतः सप्तास्व प्रयातात्मा प्रणातपः बुद्धिमानामरश्रेष्ठो रोचिस्नुःपकसाननः समुद्रोदनदो दाता मन्दाता कस्मलापः तमोघ्नो ध्वान्तता महिरिहोतो नत्करो न गुह पशुमान् प्रयतानन्दो भूतेश श्रीमतं वरः नित्योदितो नित्यरतः सुरेश सुरपूजितः अजितो विजितो जेता जङ्गमस्थवक्रमकः जीवानन्दो नित्यगामी विजेता विजयप्रदः जीवनादो नित्यगामी विजेता विजयप्रदः परज्ञानोऽग्निस्थितः स्थेयस्थविरोधनिरञ्जनः
प्रद्योतनोरतारूढः सर्वलोकप्रकाशकः ध्रुवो मेसि महावीर्यो हंस संसारतारकः सृष्टिकर्ता क्रिया हेतु मारितांडो मारुतांपतिः मरुत्वान्दः सत्वस्ता भागो भर्गो यमा कपिः वरुणेशो जगन्नाटः कृत्कृत्यो सुलोचनः विवस्वान् भानुमान् कार्य कारणस्तेजसं निधिः असङ्गगामि तिग्मां सुर्गा हर्मां सूरदीप्तादितिः सहस्रदिक्धित्रिबृन्दः सहस्रां सुर्वदीवाकरः गबाहिस्त्मान् दिदिस्त्मान् सर्गी मणिकुलयदयुतिः भास्करसूर्यकार्यज्ञा सर्वयज्ञास्ति स्नादितिः सूरज्येष्ठः सुरपतिर्भुज्नो वचसंपतिः तेजो निधिर्भ्रतेज बृहत्कीर्तिर्बृहस्पतिः अहिं मनुजोरितो दीमाना मुक्ता कीर्तिवरदनः महावैद्यो गणापतिधरणेशो गणनायकः तीव्रप्राता प्रणस्तापि तापनो विश्वतापनः कार्ता स्वरो हृषीकेश पद्मानन्दोतिनादितः पद्मनाभो मृहतारः तितिमान् केतुमान्नाभः अनाद्यन्तोच्युतो विश्वो विश्वमित्रो गृहन्निर्वरात् आमुक्ता कावचो वग्मी कंकुनी विश्वभावनः अनिमित्ता गतिः श्रेष्ठा शरण्य सर्वतोमुखः विगाही वेणुसारः समायुक्त समाकृतः धर्मकेतुर्धर्ममरतिः संहर्ता संयनो यमः प्रणतार्तिहारो वायुः सिद्धकार्यो जनेश्वरः नभो विज्ञानहस्तयः सवितात्मा मनोहरः हरिहरिर्हरो वयुरुत्थो कालानलाद्युतिः सुखसेव्यो महातेज जगतात्मेककारणम् महेन्द्रो विष्णुतु स्तोत्रं स्तुतिः प्रभाकरः सहस्रकारायुष्मान्नरोष सुखदा सुखी व्याधिः सुखदा सुखं कल्याणः कलताम्बरः आरोग्यकारणं सिद्धिर्दिव्यदीर्भहस्पतिः हिरण्येरेत आरोग्यं विद्वान् भृन्दो बुद्धमहान् प्राण्वान् धृतमान् घर्मो घर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसनः सर्वशत्रुविनाशनः प्रांसुर्विद्युतो ननो द्योतो सहस्रकिरणः कृति केयूरीभुःसन्धोप्सि भषितो भजनो नलः शरण्यातीतारोहोत खद्योतः कगनास्थनः
सर्वद्योतो भवद्योत सर्वद्युत्कारो मतः कल्याणः कल्याणकारः कल्यः कल्याकरः कविः कल्याणकृत् कैवल्यपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रसमं प्रियः उदारकर्मा सुनयः सुवर्चावकश्चो जीवः वर्चस्वी वर्चसा मिस्त्रालोकेशो वसानुगः तेजस्वी सुयसा वस्ममी वर्णध्यक्षो बलिप्रियः यशस्वी तेजनो निलयस्तेजस्वी प्रकृतिस्थाः कस्कः शीघ्रागतिर्सगुगतिमान् कागः गोपतिर्घ्राह देवेशो गोमान्केह प्रभाजनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानुसुरान्तकः रक्षोज्ञो विष्णसामनः क्रीतिसुमनः प्रियः मरीचिमालिसुमातिः कृताभिज्ञा विशेषकः शिष्टाचरः सुभाकारः स्वचाराचारतत्परः मन्दारो मातरो वेणुः क्षुद्धापक्षमपत्तिरुगुहुरुः सुविष्टो विशिष्टात्मा विद्ययो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञानः संसागो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदालयो महान् वेदमूर्ति चतुर्वेदो वेदभृद्वेदपाकरः क्रियावानि सातो जिष्णुवर्यं सर्वं प्रदः व्रतचारी व्रताधारो लोकबन्धुरुलाकृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूषणुर्भुवनपूजितः चक्रपाणिध्वजधरः सुरेशो लोकवत्सलः वाग्मीं पतिर्महाभूः प्रकृतिविकृतगुणः अन्धकारापः श्रेष्ठो युगावर्तो युगादिकृतः अप्रमेया सदा योगी निराहङ्कारतस्वरः शुभप्रदः शुभासाष्ट शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैरनकारो वृद्धिदो नलः बालभृद्बालदो बन्धुमर्तिमान् बलिनाम्बरः अनङ्गो नागरजेन्द्रः पद्मयो निर्गडेश्वरः संवत्सरारतिं नेता कलाचक्रप्रवत्ता कः पद्मेक्षणः पद्मयोनिः प्रभावानामरः प्रभुः
सुमूर्ति सुमति सोमो गोविंदो जगदादिजः पीतवासाकृनावासा दिग्वासा त्विदिव्रतिः अतीन्द्रियो नेकरूपः स्कन्दः परपुरञ्जयः शक्तिमाञ्जलदुग्भ्रवं मोक्षस्य हेतुरन्यो निजः सर्वदर्शी जितादर्शो दुःस्वप्रणसुभन्दसः माङ्गल्यकर्ता तरन्निर्वेगम् क्षमालापः सप्तक्सारो महामन्त्रो विशाखो यज्ञप्रियः विश्वकर्मा महाशक्ति द्युतिरीशो विहङ्गमः विकक्षणो दक्ष इन्द्र प्रत्युषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदा विद्येतसायः प्रभाकरो जितारूपिः सुजनोरुणशारदिः कुनासी सुरता स्कन्दो महितो भीमतो गुरुः ग्रहराजो ग्रहपतिर्ग्रहन्नस्क सत्रमण्डलः भास्करः सतानन्दो नन्दनो नरवाहनः मङ्गलोता मङ्गलवान् मङ्गल्यो मङ्गलावः मङ्गल्यचारुचारितः सीनः सर्वव्रताव्रतिः चतुर्मुखा पद्ममाली पुतात्मा प्रणतार्थिताः अकिन्कना सतावीसो निर्गुणो गुणवाचुचिः सम्पूर्णः पुण्डरीकाक्षो विद्ययो योगतात्परः सहस्रं सुकृतं मातिः सर्वज्ञः सुमती सुवाक् सुवाहनो मालदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेता प्रतिथा प्रयातत्मा स्थिरामकः सतविन्दुः सतामुखो गर्वियन्दालप्रभः धीरो महत्तरो विप्र पुराणपुरुषोत्तमः विद्याराजिदाराजो हि विद्यावान् भूतिदः स्थितः हनिरेद्यस्यावपुः श्रीमान् विपापमा बहुमङ्गलः स्वस्थिता सुरता स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः सर्गः सर्वगः सम्प्रकाशकः दयादुः सूक्ष्ममदिः सन्ति क्षेष्मक्षेपमतिप्रियः बुधारो भूपते वक्ता पवित्रात्मा त्रिलोचनः महावराः प्रियाकृताता भुक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोता महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः विचित्रार्था एकाकी सप्तसप्ति परात्परः सर्वोदतिस्थितिकरः स्थितिस्तेयः स्थितिप्रियः
निष्कलः पुष्कलो विभुवर्सुमान् वास्वाप्रियः पशुमान् वासवस्वामी वशुद्धामा वासुप्रदः बलावान् ज्ञानवांस्थ विमोनिकरस्थिरु संस्थित शङ्कलप्पयो निधाक्र भगद्वान् कारणः पः नीलकण्ठो धनाध्यक्षो सकातुर्वेदप्रियं वदः वसत्कारोद्धगाता होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणो मुग्धा सन्देनाशनो वायुर्ध्वनि शुरनामस्कृतः विग्रही विमुलो विन्दुविस्को विमलाद्युतिद्युतिमान् द्योतनो विद्युविद्यवान् विदितो बलिः घर्मदोहिमदोहासः कृष्णवर्त्मा सुजीतः सावित्री भावितो राजा विश्वामित्रो घृणी विराट् सप्तार्ची सप्ततरुङ्गः सप्तलोक नमस्कृतः सम्पूर्णोता जगन्नाद सुमना शोभनप्रियः सर्वात्मा सर्वकृत्स्थितिः सप्तिमान् सप्तमी प्रियः सुमेधा मेदिको मेद्यो मेधावी मधुसूदनः अनिगीरः पटिकालाज्ञो धूमकाकेतुसुकेतनः सुखी सुखप्रदा सौख्यं कामी कृन्ति प्रियो मुनिः सन्तापनः सन्तपाना तपस्पान्तपासम्पतिः उमापतिः सहस्रं सुप्रियकारी प्रियङ्करः आनन्दिरूपो दिजितो रत्नकान्तिप्रभामयः जगत्प्रदीपो विस्तृणो महाविस्त्री नमः दलः एकाकृतातनानः स्वर्णरातन सर्वसारिदक्रीनीरालम्बो गगनाङ्गो धर्मकर्म प्रभुवकृत् धर्मात्मा कर्मानं साक्षी प्रयत्याक्ष परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षोकारो महान् आधारभूतो रमित्मां स्थाच दन्दान्याकृतिः पापासन्तापराहृता चामनोवानचित्तायकः रोगाहर्ता राज्यदायी रमणीया गुणो नृः कालत्रयान्तरूपो मुनिवृन्दा नमस्कृतः सन्ध्यारागायकः सिद्धः सन्ध्यावन्दवनदितः साम्राज्यदाननिरतः समाराधा